परचित्रूपा काञ्चीपुरसीम्नि कामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयम् करधृतकोदण्डबाणश्रीनिपाशम् कठिनस्तनभरनम्रम् कैवल्यानन्दगन्धमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायम् कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौम सर्वस्वम् पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया पर्वतपरयाय पीनकुचभरया परतन्त्रावयमनया पङ्कजस ब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृति काञ्चीमध्यगतम् ऐन्दव किशोरशेखरम् ऐदम्बर्यं च कास्ति निगमानाम् श्रितकम्पासीमानम् शिथिलित परमशिवधैर्यमहिमानम् कलये पाटलिमानम् कञ्चन कञ्जुकित भुवन भूमानम् आधृत काञ्चीनिलया आद्यामारूढ यौवनाटोपाम् आगमवतं सकलिका आनन्दाद्वैत कन्दली मन्दे तुङ्गाभिराम कुचभर शृङ्गारितमाश्रयामि काञ्चीगतम् गङ्गाधर परतन्त्रम् शृङ्गाराद्वैततन्त्र सिद्धान्तम् काञ्चीरत्नविभूषाम् कामपि कन्दर्पसूतिकापाणीम् परमां कलामुपासे परशिववामाङ्गपीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषां चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्ध यौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसम् अरुणिम सर्वस्व सम्प्रदायेन अंकित शंकर देहाम् अंकुरितो रोज कंकणाश्लेषैः अधिकाञ्चि नित्यतरुणीम् अद्राक्षं काञ्चिदद्भुतां बालां मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्ची मनो मे मनसि च साम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोत्रमयीं अम्बुमयीमिन्दुमयीं अम्बामनुकम्पम् आदिमामीक्षे
लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पम् पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम् श्वेतामन्थरहसिते शाता मध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीता कुचसीम्नि शाश्वती माता। पुरतः कदानुकरवै पुरवैरिविमर्द पुलकिताङ्गलताम् पुनतीं काञ्चीदेशम् पुष्पायुधवीर्यसरसपरिपाटीं पुण्या कापि पुरन्ध्री पुङ्गितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमथनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीम्नि कम्पायाः तरुणिम सर्वस्वम् आद्यमद्राक्षं पौष्टिककर्म विपाकं पौष्पशरं सविदसीम्नि कम्पायाः अद्राक्षम् आतयौवनम् अभ्युदयं कञ्चिदर्धशशिमौलेः संश्रितकाञ्चीदेशे सरसिजदौर्भाग्य जागृदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकार साम्राज्ये मोदितमधुकरविशिखम् स्वादिमसमुदायसारकोदण्डम् आधृतकाञ्चीखेलनम् आदिमम् आरुण्यभेदमाकलये पुररीकृतकाञ्चीपुरीम् उपनिषदरविन्द कुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीम् उपास्महे शम्भोः येन शिशुदीर्घलोचनम् येनः परिपन्थि सन्ततं भजताम् एकाम्रनाथ जीवितम् एवं पददूरमेकमवलम्बे स्मयमानमुखम् काञ्चीमयमानम् कमपि देवताभेदम् दयमानं वीक्ष्य मुहुर्वयमानन्दम् अमृताम्बुधौ मग्नाः कुतुकजुषि काञ्चिद्देशे कुमुदतपोराशि पाकशेखरिते कुरुते मनोविहारम् कुलगिरिपरिबृढः कुलैकमणिदीपे वीक्षे मयि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितम् विद्रुमसहचरदेहम् विभ्रमसमवायसारसन्नाहम् कुरुविन्दगोत्रगात्रम् कूलचरं कमपि नौमि कम्पायाः कूलं कशकुचकुम्भम् कुसुमायुधवीर्यसारसंरम्भम् कुड्मलितकुचकिशोरैः कुर्वाणैः काञ्चीदेशसौहार्दम् कुङ्कुमशोणैर्निचितम् कुशलपथम् शम्भुसुकृतसंभारैः अङ्कितकचेन केनचिद् अन्धं करणौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम् पूरीकरोमि सन्ततमुष्मलफालेन लालितं पुंसा उपकम्पमुचितम्
रचितखेलनम् उर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसल्लाप सारयाथाख्यम् पुञ्जितकरुणम् उदञ्चितशिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जरितमृदुलहासम् पिञ्जरतनुरुचि पिनाकिमूलधनम् लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायाम् लालितपरमशिवायाम् लावण्यामृततरङ्गमालायाम् मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटीव संवदीभूता पुरुषत्रितये त्रिधा पुरन्द्रिरूपा त्वमेव कामाक्षी बाधाकरी भवाब्धेः राधाराज्यम्बुजेषु विचरन्ति आधारीकृतकाञ्चीम् बोधामृतवीचिमेव विमृशामः कलयाम्यन्त शशधर कलयाङ्कितमौलिम् अमलजेद्वलयाम् कलयामागमपीठिनिलयाम् वलयाङ्गसुन्दरीमम्बाम् शर्वादिपरमसाधक गुर्वाणीदाय कामपीठजुषे सर्वाकृतये शोणिमगर्वायास्मै समर्प्यते हृदयम् समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किं नु तादात्म्यम् जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षि बन्धो यदि भवति पुनः सिन्धूरम्भस्सु बम्भ्रमीति शिला कुण्डलिकुमारि कुटिले चण्डि चराचर सवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिधाकृतिः विदाकृतिः रचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम् शिव शिव पश्यन्ति समम् श्रीकामाक्षि कटाक्षिता पुरुषाः विपिनं भवनममित्रम् मित्रं लोष्टं च युवति बिम्बोष्टम् कामपरिपन्थि कामिनि कामेश्वरि कामपीठमध्यगते कामदुधा भव कमले कामकले कामकोटि कामाक्षि मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्याम् चण्डकरशक्रकार्मुक चन्द्रसमाभां नमामि कामाक्षी अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रमन्त्रतन्त्रमयैः
अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नाद परिणता तरुणी शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सा लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवक्षः पीठम् अङ्गजन्मरिपोः आनन्ददां भजेताम् आनन्द ब्रह्मतत्त्वबोधशिराम् ऐक्षिशिपाशाङ्कुशधरहस्तान्तम् विस्मयार्हवृत्तान्तम् अधिकाञ्चि निगमवाचाम् सिद्धान्तम् शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीम् अतुलामाद्याम् विस्फूर्तिमाद्रिये विद्याम् मूकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवति एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपम् कञ्चन काञ्चीविहारधौरेयम् पञ्चशरीयं शम्भोः वञ्चन वैदग्ध्यमूलमवलम्बे परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पितपदशिल्पां त्वां नमामि कामाक्षी आदिक्षन्मम गुरुराडादिक्षान्ताक्षरात्मिकां विद्याम् स्वादिष्टचापदण्डाम् निदिष्टामेव कामपीठगताम् तुष्यामि हर्षितस्मरशासनया काञ्चीपुरकृतासनया स्वासनया सकलजगद्भासनया कलितशम्बरासनया हेमवती कम्पायां स्थेमवती यतिमनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदेवतेन महता कुड्मलमुद्रां धुनोतु नः प्रतिभा यूनाकेनापि मिलद्येहा स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत् कोशगृहं भाति काञ्चीमध्यगतम् स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम् दग्धषडद्वारण्यम् धरदलितकुसुम्भसंवृतारुण्यम् कलयेनवतारुण्यम् कम्पातटसीम्नि किमपि कारुण्यम् अधिकाञ्चीवर्धमानाम् अतुलां करवाणि पारणामक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लविताम् बाणसिनिपाशकार्मुकपाणिममुम् कमपि कामक्रीटगतम् येन धरकोणचूडम् शोणिमपरिपाकभेदमाकलये किं वा फलति ममानेः बिम्बादरचुम्बिमन्दः
विलासमुखी संबाधकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी मञ्चे सदाशिवमये परशिवमय ललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम्। रक्ष्योऽस्मि कामपेटिलासिकया घनकृपामुराशिकया श्रुतियुवति कुन्तली मणिमालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्ची शरणे लतार्ति संहरणे मूर्तिमति मुक्तिबीजे मूर्ध्निस्तबकित चकोर साम्राज्ये मोदित कम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकम् वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमथन पुण्यकोटि पुञ्जित कविलोकसूक्तिरसधाटी मनसि मम कामकोटि विहरतु करुणा विपाक परिपाटी कुटिलं चटुलं पृथुलं मृदुलं कचनयन जघन चरणेषु अवलोकितम् अवलम्बितम् अधिकं पातटममेयमस्माभिः प्रत्युन्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेहिमं कमपि परशिवोल्लासम् विद्ये विधातृविषये कात्यायनि कालिकामकोटिकले भारति भैरवि भद्रे शाकिनि शाम्भवि शिवे स्तुवे भवतीम् मालिनि महेशचालिनि काञ्ची खेलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनपालिनि कपालिनि नमोऽस्तु देशिका इति किं शङ्के दत्तादृक्तवनु तरुणिमोन्मेषः कामाक्षि शूलपाणिः कामागमसमय यज्ञदीक्षाया वेदण्डकुम्भडम्बर वैतण्डिक कुचभरार्तमध्याय कुङ्कुमरुचे नमस्याम् शङ्करनयनामृताय रचयामः अधिकाञ्चितमणिकाञ्चन काञ्चीमधिकाञ्चि काञ्चिदद्राक्षम् अवनतजनानुकम्पाम् अनुकम्पाकूलम् अस्मदनुकूलाम् परिचितकम्पातीरम् पर्वतराजन्यसुकृतसन्नाहम् परगुरुकृपया वीक्षे परमशिवोत्सङ्ग मङ्गलाभरणम् दग्धमदनस्य शम्भोः प्रतीयसीं ब्रह्मचर्यवैदग्धीं तव देवी तरुणिमश्री चतुरिमपाको न चक्षमे मातः वदजलतमालपत्रा वसनितपत्रा करादृतखनित्रा
विहरति पुलिन्दयोषा गुञ्जाभूषा फणीन्द्रकृतवेषा अङ्केषु किनी गीते कौतुकिनी परिसरे च गायकिनी जयसि सविधेम्ब भैरव मण्डलिनी श्रवसि शङ्खकुण्डलिनी प्रणत जनतापवर्गा कृतबहुसर्गा ससिंह संसर्गा कामाक्षि मुदितभर्गा हतरिपुवर्गा त्वमेव सा दुर्गा श्रवणचलत्वे तण्डा समरोधण्डा धुतासुरशिखण्डा देवी कलितान्त्रषण्डा धृतनरमुण्डा त्वमेव चामुण्डा उर्वीधरेन्द्रकन्ये दर्वी भरितेन भक्तपूरेण गुर्वीम किञ्चनार्तिम् खर्वी कुरुषे त्वमेव कामाक्षी ताडितरिपुपरिपीडन भयहरण निपुनहलमुसला क्रोडपति भीषणमुखी क्रीडसि जगति त्वमेव कामाक्षी स्मरमथनवर्णलोला मन्मथहेला विलासमणिशाला कनकरुचिचौर्यशीला त्वमम्ब बाला कराब्जधृतमाला विमलपटी कमलकुटी पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षी पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची कुङ्कुमरुचिपिङ्गम् असृक्पङ्किलमुण्डालिमण्डितं मातः जयति तव रूपदेयम् जपपटपुस्तकवराभयकराब्जम् कनकमणिकलितभूषाम् कालाय सकलहशीलकान्तिकलाम् कामाक्षि शीलये त्वाम् कपालशूलाभिराम करकमलाम् लोहितिमपुञ्जमध्ये मोहितभुवने मुदा निरीक्षन्ते वदनं तव कुचयुगलम् काञ्ची सीमां च केऽपि कामाक्षी जलधिद्विगुणितहुतवह दिशा दिनेश्वर कलाश्विनेय नलिनै महेशि गच्छसि सर्वोत्तरकरकमलदलममलम् सत्कृतदेशिकचरणाः सबीज निर्बीजयोगनिश्रेण्या अपवर्गसौधवलभीम् आरोहन्त्यम्बकेऽपि तव कृपया अन्तरपि बहिरपि त्वम् जन्तुततेरन्तकान्तकृतहन्ते चिन्तितसन्तानवताम् सन्ततमपि तन्तनीषि महिमानम् कलमञ्जुलवागनुमित गलपञ्जरगतशुक ग्रहौत्कण्ठ्यात् अम्बरदनाम्बरं ते बिम्बफलं शम्बरारिणान्यस्तम् जय जय जगदम्ब शिवे जय जय कामाक्षि जय जयात्रिसुते जय जय महेश दयिते जय जय चिद्गगन कौमुदीधारे आर्याशतकं भक्त्या पठताम् आर्याकटाक्षेण
निस्सरति वदनकमलाद्वाणी पीयूषधोरणी